अपवर्गो नाम मोक्षः, अपवर्गः नाम मोक्षः इत्यर्थः। तर्हि अपवर्गस्य मोक्षस्य द्वारं भवति व्याकरणम्। पुनः तदेकं प्रयोजनम्। एकं वाङ्मलानां चिकित्सितं, वाङ्मलानां चिकित्सितमस्ति व्याकरणं। वाग्दोषाणां, यदा शरीरदोषाणां कृते आयुर्वेदादिकं भवति, मनसः निमित्तं मनोव्यापाराणां शुद्धीकरणाय योगादिकं भवति। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य तु वैद्यकेन इति भवन्तः जानन्ति। योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिः आनतोऽस्मि इति। पश्यतु, वाङ्मलानां चिकित्सितं नाम व्याकरणं भवति। योगेन चित्तस्य मलस्य दूरीकरणं भवति। योगेन चित्तस्य पदेन वाचां, पदशास्त्रेण, पदशास्त्रं नाम व्याकरणं। व्याकरणेन किं भवति? वाङ्मलानां चिकित्सा भवति। पुनः किं भवति? अग्रे वदामि तत् किमर्थं वदति इति। पुनः किमस्ति? सर्वविद्यानां पवित्रं। सर्वविद्या अपेक्षया सर्वासु विद्यासु किमस्ति? पवित्रं च भवति, श्रेष्ठं च भवति व्याकरणं। किमर्थम् इत्युक्ते तद् विवरणं करिष्यामि। तद् अहं वैयाकरणः इति कृत्वा अहं यत्किमपि वदामि तद् भवद्भिः अङ्गीकर्तव्यम् इति नास्ति। व्याकरणमेव इति। परन्तु व्याकरणज्ञानेन विना अन्यत् किं शास्त्रम् अध्येतुं शक्नोति? यदि व्याकरणज्ञानं नास्ति, एकपङ्क्तिरपि अग्रे गन्तुं वयं न शक्नुमः। तेन कारणेन वदति सर्वविद्यानां पवित्रम् इति। सर्वविद्यापेक्षया सर्वविद्यानां पवित्रम्। अत एव अधिविद्यं प्रकाशते। अधिविद्यं प्रकाशते इत्युक्ते सर्वेषु शास्त्रेषु व्याकरणस्य स्वीकारः अस्ति इत्यर्थः। अधिविद्यं, विद्यानां विद्या, सर्वासामपि विद्यानां विद्या अस्ति व्याकरणम्। अधिविद्या इति वदति। अधिविद्यं प्रकाशते इति। अधिविद्यं प्रकाशते इति। तर्हि एतावत् एतस्य अन्वयार्थः। तद् अपवर्गस्य द्वारं भवति, वाङ्मलानां चिकित्सितं भवति, सर्वविद्यानां पवित्रं च भवति। अर्थात् वाङ्मलानां चिकित्सितं सर्वविद्यानां पवित्रं च भवति। अत एव नास्ति तत्र, अत एव नास्ति तत्र, अत एव नास्ति इति कृत्वा भवति इति नास्ति। तत्सर्वम् अहम् अर्थबोधाय उक्तवान्। अपवर्गाणां द्वारं भवति। कंसे स्थापयतु अन्वये, कंसे स्थापयतु, द्वारं भवति। वाङ्मलानां चिकित्सितं सर्वविद्यानां पवित्रं च भवति। पुनः च भवति इति तत्र नास्ति, लिखित्वा स्थापयतु, च भवति। अत एव नास्ति तत्र, करणीयं, लेखनीयम्। अत एव इति कंसे स्थापयतु। अत एव अधिविद्यं प्रकाशते। यथा अन्वयः भवति, स्पष्टरूपेण अन्वयः भवति। अत एव किं भवति? अतिविद्। कारण बहूनां शब्दानाम् आचार्यः अत्यन्तरहस्यरूपेण श्लोकान् कथयति। तत्र अस्माभिः कांश्चन शब्दान् योजयित्वा अस्माभिः अन्वयः करणीयः भवति। अन्यथा तद् तस्य कनेक्षन् न भवति, सम्बन्धः न भवति। तर्हि एतावत् इदानीम् अन्वयेन सह वयम् अद्यतनवर्गं वयम् अत्र समापयामः। एतस्य व्याख्यानम् अहम् अग्रिमे वर्गे बुधवासरे करिष्यामि। इदानीं केवलम् अन्वयार्थः मया उक्तः, परन्तु अन्वयार्थेन वाक्यपदीयस्य कारिकाणां विवरणं न भवति, तस्य व्याख्यानं करणीयमस्ति। एतस्य व्याख्यानम् अहम् अग्रिमे वर्गे करिष्यामि। इदानीं वयम् अत्र अहं पश्यामि, वयम् अत्र समापयामः। अरे भवती तद् रेकार्ड्